भारत मम मातृभूमि, भारत मम मातृभूमि, सर्वे भारतीयाः, सर्वे भारतीयाः, मे भ्रातरः, मे भ्रातरः, अहं मम देशे निहायामि, निहायामि, अस्य समृद्धायाः, अस्य समृद्धायाः, नानाविधीनां च, नानाविधीनां च, पूर्विकसम्पत्तौ, पूर्विकसम्पत्तौ, अभिमानी च भवामि, अभिमानी च भवामि, तद्योग्यतां, तद्योग्यतां, सम्पादयितुं, सम्पादयितुं, सदा यतिष्ये च, सदा यतिष्ये च, अहं पितरौ, अहं पितरौ, गुरुं चादरिष्ये, गुरुं चादरिष्ये, बहुमानयिष्ये च, बहुमानयिष्ये च, प्रियाश्च, राष्ट्रीयभ्यः च, अहं समर्पये, अहं समर्पये, स्वसेवां, स्वसेवां, राष्ट्रियाणां, राष्ट्रियाणां, योगक्षेमं, योगक्षेमं, ऐश्वर्यस्य, ऐश्वर्यस्य, अहमेवम्, अहमेवम्, कलयामि, कलयामि, धन्यवाद। अद्यतनीय वार्ता सुप्रभातम्। अहं सेजल भवतां समक्षे सम्प्रति वार्ताः प्रस्तुतं करोमि। प्रधान वार्ताः एकं विधानसभा निर्वाचनानि, कांग्रेस दलस्य अधिरोहः, भाजपा दलस्य अवरोहः, पंचसु राज्येषु त्रीणि कांग्रेस दलाय, द्वे प्रादेशिक दलेभ्यः, द्वे SBI ऋणस्य शिखावृद्धिः वर्धिता, त्रीणि उर्जित पटेलः त्यागपत्रं समर्पितवान्, चत्वारि सौरन मानयितुं सैनिक परिशीलनं, पञ्च सार्वजनिक गतागतः सम्पूर्णतया शुल्करहितं कर्तुं लक्सेम्बर्ग् राष्ट्रं, षट् अतिवेगेन वर्धमानेषु विंशतिः नगरेषु सप्तादश नगराणि भारते एव, सप्त राष्ट्रस्य दीर्घतमः रेल रोड उपरि मार्गः पञ्चविंशतिः दिनाङ्के उद्घाटयिष्यति, अष्ट गौतम गम्भीरेण अन्ताराष्ट्रिय क्रिकेट क्रीडातः संन्यासोद्घोषणा, नव परीक्षणे विजयः यन्त्ररहित रेल यानम् अतिशीघ्रम् अधावत्, दश हिमालये भूकम्पः भविष्यति इति अध्ययनफलः, वातावरणस्य तापमानम् ईदृशम् अस्ति, अधिकतापमानं चतुस्त्रिंशत् सेल्सियस् इति, न्यूनतम तापमानं 23 सेल्सियस् इति भवतः। भवतां दिनं शुभं भवतु। धन्यवादाः। अस्य दिवसस्य सुविचारम्। सुप्रभात। अद्य अहं वदामि वर्तमान दिवसस्य सुविचारः। अष्टादश पुराणेषु व्यासस्य वचनद्वयं, परोपकारः पुण्याय पापाय परपीडनम्। धन्यवाद। वर्तमान दिवसस्य प्रसिद्धेः कारणम्। सुप्रभातम्। 14 दिसंबर इति वर्तमान दिवसस्य प्रसिद्धेः कारणम् अस्ति यत् अयं दिवसः भारते राष्ट्रिय ऊर्जा संरक्षण दिवसः इति मान्यते। धन्यवाद। अस्य दिवसस्य संस्कृत सुभाषितम्। नमो नमः। अद्य अहं वदामि आशुभारतस्य सुभाषितम्। दातव्यमिति यद्दानं दीयते नोपकारिणे, देशे काले च पात्रे च दत्तानं सात्विकं स्मृतम्। यस्याः श्लोकायाः अर्थं यद्भवति, यद्दानं कर्तव्यकार्यम् इति मत्वा दीयते, आधानलाभं न वेक्ष्य च प्रदीयते, तथा उचितस्थाने उचितसमये सर्वोचिताय जनाय समर्पणं क्रियते, तद्दानं सद्भावनायाः चिह्नं भवति। धन्यवादः। कक्षाध्यापिकाभ्यः निवेदयामि यत् ते स्वकक्षा मध्ये नैतिकभाषणम् इति गतिविधिः चालयन्तु।
नाम अदिति अद्य अहम् संस्कृत भाषायां महत्वं वदामि सम्यक् परिष्कृतं शुद्धमार्थात् दोषरहितं व्याकरणेन संस्कारितं वा यत् देव संस्कृतम् एवञ्च समुपसर्गपूर्वकात् कृतात्व निष्पन्नोऽयं शब्द संस्कृत भाषेति नाम्ना सम्बोध्यते सर्वे देवभाषा ईवारणवाणी देववाणी अमरवाणी ईवादित्यादि भिन्नार्माभिः कथ्यते इयमेव भाषा सर्वासां भारतीय भाषाणां जननी भारतीय संस्कृतेः प्राणस्वरूपा भारतीय धर्म दर्शन दिकानां प्रसारिका सर्वास्वपि विश्वभाषासु प्राचीनतमा सर्वमान्या च मन्यते अस्माकं समस्तपि प्राचीनं साहित्यं संस्कृतभाषायामेव रचितमस्ति समस्तमपि वैदिकसाहित्यं रामायणं महाभारतं पुराणानि इत्यादयः अस्यामेव भाषायां लिखिताः प्राप्यन्ते गणितं ज्योतिषं काव्यशास्त्रम् आयुर्वेदः अर्थशास्त्रं रजनीतिशास्त्रं छन्दःशास्त्रं ज्ञानविज्ञानं तत्त्वजातं च अस्यामेव संस्कृतभाषायां समुपलभ्यते अनेन संस्कृतभाषायाः विपुलं गौरवं स्वमेव सिद्ध्यति धन्यवादः येषां विद्यार्थीनाम् अद्य जन्मदिवसः अस्ति तेषां कृते हार्दिक्यः शुभकामनाः सप्तमी कक्षाया छात्राः पीपीटी मेकिंग प्रतियोगितां द्वितीयं पारितोषिकं लब्धवती एवं शिरिजा अय्यर नामधेयं सप्तमी कक्षाया छात्रा भाषणं प्रतियोगितायां इति स्पर्धाया तृतीय पुरस्कारं लब्धवती इति विद्यार्थीनां हार्दिकाः शुभकामनाः अधुना वयम् अस्माकं राष्ट्रगीतं वन्दे मातरं गास्यामः Hey!
गतम